श्रीगणेशाय नमः। श्रीसरस्वत्यै नमः। श्रीवटुकभैरवाय नमः। श्रीवटुकभैरवाष्टोत्तरस्तोत्रम् विनियोगः। ॐ अस्य श्रीवटुकभैरवनामाष्टशतकस्य आपदुद्धारणस्तोत्रमन्त्रस्य बृहदारण्यको नाम ऋषिः। श्रीवटुकभैरवो देवता। अनुष्टुप् छन्दः। ह्रीं बीजं वटुकायेति शक्तिः। प्रणवः कीलकम् अभीप्सिद्ध्यर्थे पाठे विनियोगः। ॐ ह्रीं ह्रौं नमः शिवाय। ध्यानम्। ॐ करकलितकपालः कुण्डलीदण्डपाणिस्तरुणतिमिरनीलव्यालयज्ञोपवीति क्रतुसमये सपर्या विघ्नविच्छेदहेतुर्जयति वटुकनाथः सिद्धिदः साधकानाम्। ॐ भैरवो भूतनाथस्य भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालस्य क्षेत्रदः क्षत्रियो विराट् श्मशानवासी मांसांसी खरपराशी स्मरान्तकः रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालसमनः कलाकाष्ठातनूकविः त्रिनेत्रो बहुनेत्रस्य तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागपाशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकपः त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रियः वटुको बहुवेशस्य खट्वाङ्गावरधारकः भूताध्यक्षः पशुपतिः भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधिशस्य ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखा भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मुण्डी च नागयज्ञोपवीतकः जिह्मणो मोहनस्तंभी मारणः क्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो प्रत्यहामुण्डभूषितः बलिभुग्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधिः कान्तः कामिनी वशकृद्वशी सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरतीवहि अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्यं सर्वकामदं यैदं पठते स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चित् नैव भूतभयं तथा न च मारीभयं तस्य ग्रहराजभयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित् पातकानां भयं नैव पठेत् स्तोत्रमनुत्तमं मारीभये राजभये तथा च राज्ञिजे भये औत्पातिकभये चैव तथा दुःस्वप्नजे भये बन्धने च तथा घोरे
पठेत् स्तोत्रमनुत्तमं सर्वं प्रशमनं याति भयं भैरवकीर्तनात् 11,000 तु पुरःसरणमुच्यते यस्त्रिसन्ध्यं पठेद्देवी संवत्सरमतन्द्रितः ससिद्धिमाप्नुयादिष्टां दुर्लभोऽपि च मानवः 6 मासान् भूमिकामस्तु जपित्वा प्राप्नुयान्महीम् राजशत्रुविनाशार्थं पठेन्मासाष्टकं यदि रात्रौ वा जपते देवी नाशयेत् सर्वशत्रुकान् जपेन्मासत्रयं मर्त्यो राजानां वशमानयेत् धनार्थी च सुतार्थी च दारार्थी चापि मानवः पठेन्मासत्रयं देवी वारमेकं तथा निशि धनं पुत्रं तथा दारान् प्राप्नुयान्नात्र संशयः रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् भीतो भयात् प्रमुच्येत देवी सत्यं न संशय निगडैः सापि यो बद्धः कारागृहनिपातितः शृङ्खलाबन्धनप्राप्तः पठेच्चेद्यदि वा निशम् यान् यान् समीहते कामास्तांस्तांस् प्राप्नोति निश्चितम् अप्राकाश्यमिदं गुह्यं न देयं यस्य कस्यचित् सुकुलीनाय शान्ताय ऋजवे दम्भवर्जिते दद्यात् स्तोत्रमिदं पुण्यं सर्वकामफलप्रदम् इति श्रुत्वा ततो देवी नामाष्टशतमुत्तमम् सन्तोषं परमं प्राप्य भैरवस्य महात्मनः भैरवस्य प्रसन्नोऽभूत् सर्वलोकमहेश्वरी भैरवस्तु प्रहष्टोऽभूत् सर्वगः परमेश्वरः जजाप परया भक्त्या सदा सर्वेश्वरेश्वरीम् इति श्रीरुद्रयामले ईश्वरपार्वती संवादे वटुकभैरवस्तोत्रं सम्पूर्णम् विनियोगः ॐ अस्य श्रीवटुकभैरवनामाष्टशतकस्य आपदुद्धारणस्तोत्रमन्त्रस्य बृहदारण्यको नाम ऋषिः श्रीवटुकभैरवो देवता अनुष्टुप्छन्दः ह्रीं बीजं वटुकायेति शक्तिः प्रणवः कीलकम् अभीप्सिद्ध्यर्थे पाठे विनियोगः ॐ ह्रीं ह्रौं नमः शिवाय ध्यानम् ॐ करकलितकपालः कुण्डलीदण्डपाणिस्तरुणतिमिरनीलव्यालयज्ञोपवीति क्रतुसमये सपर्या विघ्नविच्छेदहेतुर्जयति वटुकनाथः सिद्धिदः साधकानाम् ॐ भैरवो भूतनाथस्य भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालस्य क्षेत्रदः क्षत्रियो विराट् श्मशानवासी मांसांसी खरपराशी स्मरान्तकः रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालसमनः कलाकाष्ठातनूकविः त्रिनेत्रो बहुनेत्रस्य तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागपाशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकपः
त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रियः वटुको बहुवेशस्स खट्वाङ्गावरधारकः भूताध्यक्षः पशुपतिः भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधिसस्स ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखा भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मुण्डी च नागयज्ञोपवीतकः जिह्मणो मोहनस्तंभी मारणः क्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो प्रत्यहामुण्डभूषितः बलिभुग्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधिः कान्तः कामिनी वशकृद्वशी सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरतीव हि अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्यं सर्वकामदं यैदं पठते स्तोत्रं नामाष्टशतमुत्तमं न तस्य दुरितं किञ्चित् नैव भूतभयं तथा न च मारीभयं तस्य ग्रहराजभयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित् पातकानां भयं नैव पठेत् स्तोत्रमनुत्तमं मारीभये राजभये तथा चौराग्निजे भये औत्पातिकभये चैव तथा दुःस्वप्नजे भये बन्धने च तथा घोरे पठेत् स्तोत्रमनुत्तमं सर्वं प्रशमनं याति भयं भैरवकीर्तनात् 11,000 तु पुरःसरणमुच्यते यस्त्रिसन्ध्यं पठेद्देवी संवत्सरमतन्द्रितः ससिद्धिमाप्नुयादिष्टां दुर्लभोऽपि च मानवः षड्मासान् भूमिकामस्तु जपित्वा प्राप्नुयान्महीन् राजशत्रुविनाशार्थं पठेन्मासाष्टकं यदि रात्रौ वा जपते देवी नाशयेत् सर्वशत्रुकान् जपेन्मासत्रयं मर्त्यो राजानां वशमानयेत् धनार्थी च सुतार्थी च दारार्थी चापि मानवः पठेन्मासत्रयं देवी वारमेकं तथा निशि धनं पुत्रं तथा दारान् प्राप्नुयान्नात्र संशयः रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् भीतो भयात् प्रमुच्येत देवी सत्यं न संशयः निगडैः सापि यो बद्धः कारागृहनिपातितः शृङ्खलाबन्धनप्राप्तः पठेच्चेद्यदि वा निशं यान् यान् समीहते कामास्तांस्तांस् प्राप्नोति निश्चितम् अप्राकाश्यमिदं गुह्यं न देयं यस्य कस्यचित् सुकुलीनाय शान्ताय ऋजवे दम्भवर्जिते दद्यात् स्तोत्रमिदं पुण्यं सर्वकामफलप्रदम् इति श्रुत्वा ततो देवी नामाष्टशतमुत्तमं सन्तोषं परमं प्राप्य भैरवस्य महात्मनः भैरवस्य प्रसन्नोऽभूत् सर्वलोकमहेश्वरी भैरवस्तु प्रहष्टोऽभूत् सर्वगः परमेश्वरः जजाप परया भक्त्या सदा सर्वेश्वरेश्वरीम् इति श्रीरुद्रयामले ईश्वरपार्वती संवादे
वटुकभैरवस्तोत्रं सम्पूर्णम्। विनियोगः। ॐ अस्य श्रीवटुकभैरवनामाष्टशतकस्य आपदुद्धारणस्तोत्रमन्त्रस्य बृहदारण्यको नाम ऋषिः। श्रीवटुकभैरवो देवता। अनुष्टुप् छन्दः। ह्रीं बीजं वटुकायेति शक्तिः। प्रणवः कीलकम्। अभीप्सिद्ध्यर्थे पाठे विनियोगः। ॐ ह्रीं ह्रौं नमः शिवाय। ध्यानम्। ॐ करकलितकपालः कुण्डलीदण्डपाणिस्तरुणतिमिरनीलव्यालयज्ञोपवीति क्रतुसमये सपर्याविघ्नविच्छेदहेतुर्जयति वटुकनाथः सिद्धिदः साधकानाम्। ॐ भैरवो भूतनाथस्य भूतात्मा भूतभावनः क्षेत्रज्ञः क्षेत्रपालस्य क्षेत्रदः क्षत्रियो विराट् श्मशानवासी मांसांसी खरपराशी स्मरान्तकः रक्तपः पानपः सिद्धः सिद्धिदः सिद्धिसेवितः कंकालः कालसमनः कलाकाष्ठातनूकविः त्रिनेत्रो बहुनेत्रस्य तथा पिङ्गललोचनः शूलपाणिः खड्गपाणिः कंकाली धूम्रलोचनः अभीरुर्भैरवीनाथो भूतपो योगिनीपतिः धनदो धनहारी च धनवान् प्रतिभानवान् नागहारो नागपाशो व्योमकेशः कपालभृत् कालः कपालमाली च कमनीयः कलानिधिः त्रिलोचनो ज्वलन्नेत्रस्त्रिशिखी च त्रिलोकपः त्रिनेत्रतनयो डिम्भः शान्तः शान्तजनप्रियः वटुको बहुवेशस्य खट्वाङ्गावरधारकः भूताध्यक्षः पशुपतिः भिक्षुकः परिचारकः धूर्तो दिगम्बरः सौरिर्हरिणः पाण्डुलोचनः प्रशान्तः शान्तिदः शुद्धः शङ्करप्रियबान्धवः अष्टमूर्तिनिधिशस्य ज्ञानचक्षुस्तपोमयः अष्टाधारः षडाधारः सर्पयुक्तः शिखीसखा भूधरो भूधराधीशो भूपतिर्भूधरात्मजः कंकालधारी मुण्डी च नागयज्ञोपवीतकः जिह्मणो मोहनस्तंभी मारणः क्षोभणस्तथा शुद्धो नीलाञ्जनप्रख्यो प्रत्यहामुण्डभूषितः बलिभुग्नाथो बालो बालपराक्रमः सर्वापत्तारणो दुर्गो दुष्टभूतनिषेवितः कामी कलानिधिः कान्तः कामिनी वशकृद्वशी सर्वसिद्धिप्रदो वैद्यः प्रभुर्विष्णुरतीवहि अष्टोत्तरशतं नाम्नां भैरवस्य महात्मनः मया ते कथितं देवी रहस्यं सर्वकामदम् यैदं पठते स्तोत्रं नामाष्टशतमुत्तमम् न तस्य दुरितं किञ्चित् नैव भूतभयं तथा न च मारीभयं तस्य ग्रहराजभयं तथा न शत्रुभ्यो भयं किञ्चित् प्राप्नुयान्मानवः क्वचित् पातकानां भयं नैव पठेत् स्तोत्रमनुत्तमम् मारीभये राजभये तथा च राज्ञिजे भये औत्पातिकभये चैव तथा दुःस्वप्नजे भये बन्धने च तथा घोरे पठेत् स्तोत्रमनुत्तमम् सर्वं प्रशमनं याति भयं भैरवकीर्तनात् 11,000 तु पुरस्सरणमुच्यते यस्त्रिसन्ध्यं पठेद्देवी
संवत्सरमतन्द्रितः ससिद्धिमाप्नुयादिष्टां दुर्लभोऽपि च मानवः षड्मासान् भूमिकामस्तु जपित्वा प्राप्नुयान्महीम् राजशत्रुविनाशार्थं पठेन्मासाष्टकं यदि रात्रौ वा जपते देवी नाशयेत् सर्वशत्रुकान् जपेन्मासत्रयं मर्त्यो राजानां वशमानयेत् धनार्थी च सुतार्थी च दारार्थी चापि मानवः पठेन्मासत्रयं देवी वारमेकं तथा निशि धनं पुत्रं तथा दारान् प्राप्नुयान्नात्र संशयः रोगी रोगात् प्रमुच्येत बद्धो मुच्येत बन्धनात् भीतो भयात् प्रमुच्येत देवी सत्यं न संशय निगडैः सापि यो बद्धः कारागृहनिपातितः शृङ्खलाबन्धनप्राप्तः पठेच्चेद्यदि वा निशम् यान् यान् समीहते कामास्तास्तास्प्राप्नोति निश्चितम् अप्राकाश्यमिदं गुह्यं न देयं यस्य कस्यचित् सुकुलीनाय शान्ताय ऋजवे दम्भवर्जिते दद्यात् स्तोत्रमिदं पुण्यं सर्वकामफलप्रदम् इति श्रुत्वा ततो देवी नामाष्टशतमुत्तमम् सन्तोषं परमं प्राप्य भैरवस्य महात्मनः भैरवस्य प्रसन्नोऽभूत् सर्वलोकमहेश्वरी भैरवस्तु प्रहष्टोऽभूत् सर्वगः परमेश्वरः जजाप परया भक्त्या सदा सर्वेश्वरेश्वरीम् इति श्रीरुद्रयामले ईश्वरपार्वती संवादे वटुकभैरवस्तोत्रं सम्पूर्णम्।